भस्म, जलमिति भस्म, व्योमेति भस्म, मन एतानि विमोक्षाय त्र्यम्बकं यजामहे उर्वारुकमिव बन्धनात् चिद्रूपिणी महामाये तिष्ठदेवी शिखाबण्डे विष्णोर्नाम सहस्राणि। ओम केशवाय नमः स्वाहा, ओम माधवाय नमः स्वाहा, ओम विष्णवे नमः, ओम त्रिविक्रमाय नमः, ओम श्रीधराय नमः, ओम पद्मनाभाय नमः, ओम संकर्षणाय नमः, ओम प्रद्युम्नाय नमः, ओम पुरुषोत्तमाय नमः, ओम नारसिंहाय नमः, ओम जनार्दनाय नमः, ओम हरणे नमः, ओम प्रणवस्य ऋषिः देवता गायत्री प्राणायामे ओम भूः ओम स्वाहा ओम जनः ओम सत्याम रसोऽमृतां ब्रह्म भुवर्भुवः स्वरो ओम विष्णुर विष्णुर प्राण प्राण श्रोत्रं श्रोत्रं हृदयं शिरः शिखा बाहुभ्यां यशो बलम् अपवित्र पवित्रो वा यस्मरेत् पुण्डरीकाक्ष सर्वं शुचिः। ओम भूः पुनातो, ओम स्वाहा पुनातो, ओम जनः पुनातो, ओम सत्यं पुनातो, ओम भूर्भुवः स्वः सर्वं पुनातु ममोपातो क्षयो श्री प्रीत्यर्थं संध्यो करिष्ये।